घृतं विवक्षे घृतमस्य योनि घृते शुद्धो घृतमस्य धाम अनुपधमा स्वाहा नवनीत समुत्पन्ना सर्वसन्तोषकारकं घृतं तुभ्यं प्रदस्यामि स्नानात् प्रतिगृह्यतां श्रीनारायणाय नमः। घृतस्नानं समर्पयामि। घृतस्नानान्ते पुनः आत्मजलं समर्पयामि। ॐ घृतस्नानान्ते पुनः मधुस्नानम्। ॐ मधुवातारितायते मधुछन्दवः माधुर्नः सन्तो दधिः मधुमत्यामते खसोपपार्थिविन्दयः मध्योरत्नापिता मधुमानो वनस्पति मधुमास्तु सूर्य माधुर्गावो भवन्तु नः। श्रीनारायणाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते पुनः आत्मजलं समर्पयामि। मदस्नाति शक्रस्नानम्। ॐ अपागं रसपर्वसमं सूचे सन्तुं समाहितम् अपागं रसजोरस्तम्भो ज्ञानमुतमं वपयामा घृतासद इक्षुसारसमुद्भूतं सर्गा पुष्टिकारकं मलाभारिका दिव्या स्नानार्थ प्रतिगृहतानां भवति श्रीनारायणाय नमः। सर्गस्नानं समर्पयामि। सर्गस्नानान्ते आत्मजलं समर्पयामि। मिलित पंचामृत स्नानम्। ॐ हरि ओं मा पञ्चनद्य सरस्वती सरस्वती तु पञ्चधातो देशे भवति सन्तः भूर्वस्व भवति श्रीनारायणाय नमः। मिलित पंचामृत स्नानं समर्पयामि। पंचामृत स्नानान्ते पुनः आत्मजलं समर्पयामि। गङ्गोदकस्नानम्। ॐ गङ्गे यमुनस्यैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेस्त्वं सन्निधिं कुरु ब्रह्माण्डोदरे तीर्थानां करे विश्रान्तिर्वे ते सत्ये देवे सार्धसन्ते दिवाकरः। श्रीनारायणाय नमः। गन्धोदकस्नानं गङ्गोदकस्नानं समर्पयामि। गन्धोदक ॐ मार्यं गन्धद्वारान्तरासां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे श्रियं मा श्रीनारायणाय नमः। गन्धोदकस्नानं समर्पयामि। गन्धोस्नानान्ते पुनः आत्मजलं समर्पयामि। हरिः ओं त्र्यम्बकस्नानम्।